प्रधानमंत्री नरेन्द्र मोदी अद्य केरले तमिलनाडौ पुदुच्चेर्यां च आहत्य जनसभात्रयं सम्बोधयिष्यति। सर्वप्रथमं श्रीमोदी केरले पलक्कडे एकां जनसभां सम्बोधयिष्यति। भाजपा दलीय कार्यकर्तुः वृद्धमातुः मृत्युमभिलक्ष्य भाजपा दलीयेन प्रतिनिधिमण्डलं पश्चिम बंगालस्य राज्यपालेन सह संभाषितवत्। मृत्योः उत्तरदायिने कठोरतर दण्डाय अध्यर्थना। महाराष्ट्रं कर्णाटकं च समेत्य देशस्य अष्टसु राज्येषु कोविड ऊनविंशति संक्रमणस्य नूतन प्रकरणेषु अनारतं वृद्धिः भवति। महाराष्ट्रे एकस्मिन् एव 44,000 नूतनानि प्रकरणानि समक्षम् आगतानि। भारतस्य सूच्यौषध मैत्री अभियानं पराकाष्ठायामस्ति। सम्प्रति भारतीय सूच्यौषधानि पराग्वे, नाइजर, जिम्बाब्वे, फिजी देशैः सम्प्राप्तानि। विदेशमन्त्रिणा सुब्रह्मण्यम् जयशंकरेण ट्वीट संदेश द्वारा एतद्विषये संसूचितम्। विदेशमन्त्री सुब्रह्मण्यम् जयशंकर अद्य अफगानिस्तान सम्बद्धायाः हार्ट ऑफ एशिया इस्तांबुल इति प्रक्रियायाः नवमे मन्त्रिस्तरीय सम्मेलने सहभागितां करिष्यति। अभिवादये हमस्मि हेमलता अत्र भवताम भवतीनां च स्वागतम। डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी अद्य केरले तमिलनाडौ पुदुच्चेर्यां च आहत्य जनसभात्रयं सम्बोधयिष्यति। सर्वप्रथमं श्रीमोदी केरले पलक्कडे एकां जनसभां सम्बोधयिष्यति। ततः तमिलनाडोः धारापुरे जनान् सम्बोध्य अन्ते असौ पुदुच्चेर्यां एकां सार्वजनिक सभां सम्बोधयिष्यति। तत्रैव गृहमन्त्री भाजपादलस्य वरिष्ठ नेता च अमितशाहः द्वितीय चरणाय पश्चिम बंगाले तद्दलाय नैर्वाचनिकं प्रचारं करिष्यति। अमितशाहस्य नन्दीग्रामे पश्चिमीय डेबरा पंसकुरायां च मार्गीय संचरण कार्यक्रमाः सन्ति। अस्मिन्नेव क्रमे अमितशाहः डायमंड हार्बर क्षेत्रे अपि एकां जनसभां सम्बोधयिष्यति। भाजपा दलाध्यक्षः जगत प्रकाश नड्डा अद्य असमराज्ये जनसभात्रयं सम्बोधयिष्यति। असम पश्चिम बंगालयोः विधानसभा निर्वाचनानां द्वितीय चरणाय प्रचार अभियानम् अद्य सायं विरामं प्राप्स्यति। पश्चिम बंगाले द्वितीय चरणान्तर्गतं अप्रैल मासस्य प्रथमे दिनांके 30 विधानसभा क्षेत्रेष् मतदानानि भविष्यन्ति। अस्मिन् चरणे 170 प्रत्याशिनां राजनैतिक भाग्य निर्णयः भविष्यति। असमराज्यस्य द्वितीय चरणे विधानसभायाः 39 आसनेभ्यः 45,300 प्रत्याशिनः निर्वाचनांगणे सन्ति। भाजपादलीय कार्यकर्तुः वृद्धमातुः मृत्युम् अभिलक्ष्य भाजपादलीयेन प्रतिनिधिमण्डलं पश्चिम बंगालस्य राज्यपालेन सह सम्भाषितवत्। प्रतिनिधिमण्डलेन मृत्योः उत्तरदायिने कठोरतर दण्डाय अध्यर्थना कृता। विगतदिनेषु उत्तरीये दमदमे भाजपादलीयः कार्यकर्ता आक्रान्तः। आक्रमणे तस्य माता व्रणिता जाता, पश्चात् च तदीय मातुः मृत्युः अभवत्। सम्प्रति राज्ये अत्र प्रकरणे राजनीतिः भवति। भाजपादलेन तृणमूल कांग्रेस दलम् आक्षिप्तमस्ति। गृहमन्त्रिणा अमितशाहेन भारतीय जनता पार्टीति दलस्य राष्ट्रिय अध्यक्षेण जेपी नड्डा इत्यनेन च दलीय कार्यकर्तुः मातुः मृत्युम् अभिलक्ष्य गम्भीरः शोकः प्रकाशितः। राष्ट्रपतिना रामनाथ कोविन्देन लोकसभायाः 17 सत्रम् अवसितम्। ध्यानास्पदमस्ति यत् इदं सत्रम् जनवरी मासस्य 39 दिनांके आरब्धमासीत्। राष्ट्रपतिना राज्यसभा सत्रस्य अपि अवसानाय घोषणा कृता। अस्य मासस्य 35 दिनांके उच्चसदनम् स्थगितीकृतम् आसीत्।
विदेशमंत्री सुब्रमण्यम जयशंकर अद्य अफगानिस्तान सम्बद्धाया हार्ट ऑफ एशिया इस्तांबुल इति प्रक्रियाया नवमे मंत्री स्तरीय सम्मेलने सहभागितां करिष्यति। श्री जयशंकर सम्मेलनस्य अनन्तरं अन्येषां सहयोगी देशानां नेतृभिः समं अपि मेलिष्यति। हार्ट ऑफ एशिया इस्तांबुल इति प्रक्रियाया अन्तर्गतं व्यापार वाणिज्य निवेशेषु विश्वास निर्माणाय प्रमुख देशत्वेन भारतम् अनेन क्षेत्रेण सह अफगानिस्तानस्य सुष्ठु आर्थिक एकीकरणाय क्षेत्रीय सम्पर्कं दृढतरं कर्तुं उत्तमान प्रयासान अकरोत्। भारतम् अफगानिस्तानयोः नगरेषु ईराने च चाबहार नौपत्तनस्य संचालनाय समर्पितं एयर फ्रेड कॉरिडोर इत्यपि अस्याम दिशायां कश्चन पदक्षेपः अस्ति। अफगानिस्ताने शान्त्यै समृद्धयै स्थिरतायै च महत्वपूर्ण हितधारक रूपेण भारतेन अफगानिस्तानस्य सम्बद्धासु अन्तर्राष्ट्रिय प्रक्रियासु रचनात्मिका भूमिका निर्व्यूढा। साम्प्रतं भारतस्य सूच्यौषध मैत्री अभियानं पराकाष्ठायामस्ति। भारतीय सूच्यौषधानि पराग्वे नाइजर जिम्बाब्वे फिजी देशैः सम्प्राप्तानि। विदेशमन्त्रिणा सुब्रमण्यम जयशंकरेण ट्वीट संदेश द्वारा एतद्विषये संसूचितम्। भारतस्य सूच्यौषध मैत्री अभियानान्तर्गतं भारतं स्वीयेभ्यः प्रतिवेशी देशेभ्यः कोरोना संक्रमण प्रतिरोधी सूच्यौषधानि प्रददाति। अधुनावधि मालदीवम भूटानम बांग्लादेशम नेपालम श्रीलंकाम म्यांमारम समेत्य सप्तत्यधिकैः देशैः सूच्यौषधानि प्राप्तानि। महाराष्ट्रम कर्नाटकम च समेत्य देशस्य अष्टसु राज्येषु कोविड ऊनविंशति संक्रमणस्य नूतन प्रकरणेषु अनारतम वृद्धि भवति। परञ्च महाराष्ट्रे गतदिने कोविड प्रकरणेषु स्वल्पा अपचिति दृष्टा। स्वास्थ्य विभागस्य अनुसारी महाराष्ट्रे एकस्मिन् एव दिने 44,000 नूतनानि प्रकरणानि समक्षम आगतानि। एतदतिरिच्य महाराष्ट्रे संक्रमणात् 2,100 रोगिण मृता। कोविड जन्या मृत्युमिति महाराष्ट्रे प्रतिशतम 1.98 मिता अस्ति। तत्रैव चतुष्पञ्चाशदधिकाष्टशतोत्तरविंशतिसहस्रं जनाः स्वस्थीभूय गृहं प्रत्यागताः। अपरतः भारतेन अल्पसमये एव जनेभ्यः सूच्यौषधानि प्रदाय महत्वपूर्णा उपलब्धिः अर्जिता। सम्प्रति समग्रे अपि विश्वे भारतं सूच्यौषधवितरण प्रसंगे प्रथमत्वेन अस्ति। अधुनावधि 6.5 कोटितः अपि अधिकेभ्यः जनेभ्यः सूच्यौषधानि प्रदत्तानि। प्रधानमन्त्रिणा परीक्षा योद्धी पुस्तकस्य नवीन संस्करणं सामाजिक अन्तर्जाल पटले सम्भाजितम्। पुस्तकस्य नूतन संस्करणस्य घोषणां कुर्वन् प्रधानमन्त्री अवदत् यत् परीक्षायाः पूर्वं एतत् पुस्तकं छात्राणाम् आपीडं न्यूनीकर्तुम् उपायान् प्रस्तोष्यति। प्रधानमन्त्रिणा ट्वीट सन्देशे लिखितं यत् परीक्षा सत्रं प्रारब्धं भविष्यति। अत्र स्थितौ परीक्षा योद्धृणां कृते किञ्चित् नूतनं संस्करणं उपलब्धमस्ति। संस्करणं संविभाजयन् अहं प्रसन्नताम् अनुभवामि। पुस्तके नैके रोचक क्रियाकलापाः उपायाः च सन्ति। परीक्षायाः पूर्वं आपीडमुक्त्यै अनेके उपायाः पुस्तके एव सन्ति। संयुक्त राज्य अमेरिकायाः वाणिज्य प्रतिनिधि भूतया कैथरीन ताई इत्यनया प्रोक्तम अस्ति यत् संयुक्त राज्य अमेरिका 2023 तमाप्तिकं वाणिज्य निवेश परं संधिम अनुसृत्य म्यांमारेण समं वाणिज्य संबंधम एतत्कालतः एव स्थगितं करोति इति। ध्यातव्यमस्ति यत् फेब्रुअरी मासस्य आरम्भतः तत्रत्य सैन्य प्रदर्शन विरोधाय आरब्धेषु विरोध प्रदर्शनेषु शनिवासरीयं विरोधि प्रदर्शनं सर्वाधिकं हिंसायुतं सिद्धम्। अस्मिन् दिने 14,100 संख्याकाः प्रदर्शनकारिणः हताः इति विशेषः। एकस्य विवरणस्य आधारेण प्रायः 10 वर्षानन्तरं आगतस्य सैन्य प्रशासनस्य विरोधाय विहितेषु प्रदर्शनेषु तत्रत्याः सहस्रशः नागरिकाः सन्ति मारिताः, येषु छात्राः श्रमिक नेतारः किञ्च बालाः अबलाश्च महिलाः अपि सन्ति।
एतस्मात् कारणात् अन्तर्राष्ट्रिय समुदायः अपि आश्चर्यान्विताः इव। तावत् कैथरीन ताई इत्यनया उक्तं यत् समग्रः अपि घटनाक्रमः तत्रत्यं लोकतन्त्रम् अथ तत्रत्यान् शान्तिं समन्वितान् जनाश्च निर्बलयति इत्येवं प्रतिभाति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मंगलम्। देख रहे हैं डीडी कशिर।